श्री परमात्मने नमः। अथ श्री त्रिपुरसुन्दरी स्तोत्र। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयां अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयां अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे
देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयां अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं
हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडाम् हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीम् नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडाम् हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं
पञ्चबाणधनुर्बाणो पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणो पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां
सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां
वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं
काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं। शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं। सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं। पञ्चबाणधनुर्बाणौ पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयां अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं। अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं। शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं। सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं। पञ्चबाणधनुर्बाणौ पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयां अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं।
अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं
षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणौ पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं
पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां
शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे
देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु।